श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम् विनियोगः। ओम अस्य श्रीकृष्णाष्टोत्तरशतनामस्तोत्रस्य श्रीशेषऋषिः अनुष्टुप् छन्दः। श्रीकृष्णो देवता श्रीकृष्णप्रीत्यर्थे श्रीकृष्णाष्टोत्तरशतनाम जपे विनियोगः। ओम श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रे सहस्रेश त्रिभंगो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं
शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रेः परिवृतः सर्वसिद्धि समृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुंद प्रसादकः षोडशस्त्रेसहस्रेश त्रिभंगो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर् मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम
परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्यवर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणामगतीनां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धि समृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेश त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर् मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः
पुण्यश्लोकस्तीर्थकरो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रेसहस्रेश त्रिभंगो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता
बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीय फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडा समासक्त गोपी वस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रेसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत
विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेश त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता
नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर् मुरारिर् नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रिसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः
वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर् मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रैः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रेसहस्रेशस्त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः
वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी
बलभद्र प्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रे सहस्रेश त्रिभंगो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर् मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत् पुत्रपौत्रेः परिवृतः सर्वसिद्धिसमृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो
वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रेसहस्रेश त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदां पतिः वत्सपालन संचारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर् यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक्सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदममुत्राणा मगतीनां गतिप्रदं धनावहं दरिद्राणां जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने
नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रैः परिवृतः सर्वसिद्धि समृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्। ॐ श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाम्बुजायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतनवाहारी मुचुकुन्दप्रसादकः षोडशस्त्रेसहस्रेश त्रिभङ्गो मधुराकृतिः शुकवागमृताब्धिन्दुर्गोविन्दो गोविदाम्पतिः वत्सपालनसञ्चारी धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी सूर्यकोटिसमप्रभः इलापतिः परञ्ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धरता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः शमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूर महायुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिर्ब्रह्मचारी च कृष्णाव्यसनकर्कशः शिशुपालशिरच्छेत्ता दुर्योधनकुलान्तकृत विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुवाद्यविशारदः वृषभासुरविध्वंसी बकारिर्बाणबाहुकृत युधिष्ठिरप्रतिष्ठाता बर्हि बर्हावतंसकः पार्थसारथिव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशनः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्त गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थकरो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वगृहरूपी परात्परः इत्येवं कृष्णदेवस्य नाम्नामष्टोत्तरं शतं कृष्णेन कृष्णभक्तेन श्रुत्वा गीतामृतं पुरा स्तोत्रं कृष्णप्रियकरं कृतं तस्मान्मया पुरा कृष्णनामामृतं नाम परमानन्ददायकम् अनुपद्रवदुःखघ्नं परमायुष्य वर्धनं दानं श्रुतं तपस्तीर्थं यत्कृतं त्विह जन्मनि पठतां शृण्वतां चैव कोटिकोटिगुणं भवेत् पुत्रप्रदमपुत्राणां मगतीनां गतिप्रदं धनावहं दरिद्राणां
जयेच्छूनां जयावहं शिशूनां गोकुलानां च पुष्टिदं पुष्टिवर्धनं वातग्रहज्वरादीनां शमनं शान्तिमुक्तिदं समस्तकामदं सद्यः कोटिजन्माघनाशनम् अन्ते कृष्णस्मरणदं भवतापभयापहं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने। इमं मन्त्रं महादेवी जपन्नेव दिवानिशं सर्वग्रहानुग्रहभाक् सर्वप्रियतमो भवेत्। पुत्रपौत्रेः परिवृतः सर्वसिद्धि समृद्धिमान् निर्विश्य भोगानन्तेऽपि कृष्णसायुज्यमाप्नुयात्।